मेरे चैनल पर आप सभी का फिर से स्वागत है। आज हम आपको माँ लक्ष्मी का दिव्य मंत्र सुनाने जा रहे हैं। कहते हैं जिस किसी ने भी माँ लक्ष्मी के इस दिव्य मंत्र का जाप किया उसके ऊपर अथाह धन की वर्षा हुई तथा उसके सभी आर्थिक कार्य संपूर्ण हुए। ये माँ लक्ष्मी का बहुत ही दिव्य धन प्राप्ति मंत्र है। तो चलिए जानते हैं महालक्ष्मी का वो दिव्य मंत्र। उससे पहले यदि आपने मेरी इस वीडियो को लाइक नहीं किया तो लाइक कर दे और चैनल पर नए हैं तो चैनल को जल्दी से जल्दी सब्सक्राइब कर दे। प्रिय भक्तों, इस बात का विशेषकर ध्यान रखें कि मंत्र का जाप पूरे सच्चे मन से तथा श्रद्धापूर्वक करें, तभी आपको इसका लाभ मिलता है, अन्यथा नहीं। मंत्र: धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य निधि पद्माधिभाय च भगवान तत्प्रसादने धन धान्यादि संपदम। धन्दाय नमस्तुभ्य। निधिपद्माधिभाय च भगवान् तत्प्रसादने धनधान्यादिसम्पदम्। धनदाय नमस्तुभ्यं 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 निधिपद्माधिभाय च भगवान् तत्प्रसादने धनधान्यादिसम्पदम्। धनदाय नमस्तुभ्यं। निधिपद्माधिभाय च भगवान् तत्प्रसादने धनधान्यादिसम्पदम्। धनदाय नमस्तुभ्य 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 निधिपद्माधिभाय च भगवान् तत्प्रसादने धनधान्यादिसम्पदम्। धन्दाय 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 नमस्तुभ्य निधिपद्माधिभाय च भगवान् तत्प्रसादने धनधान्यादिसम्पदम्।